उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनाशं नमाम्यहम्। उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनाशं नमाम्यहम्। उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनाशं नमाम्यहम्। उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनाशं नमाम्यहम्। उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनाशं नमाम्यहम्। उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनाशं नमाम्यहम्। उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनाशं नमाम्यहम्। उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनाशं नमाम्यहम्। उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनाशं नमाम्यहम्। उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनाशं नमाम्यहम्। उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनाशं नमाम्यहम्। उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनाशं नमाम्यहम्। उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनाशं नमाम्यहम्। उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनाशं नमाम्यहम्। उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनाशं नमाम्यहम्। उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनाशं नमाम्यहम्। उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनाशं नमाम्यहम्। उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनाशं नमाम्यहम्। उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं
दिव्यतेजं सर्वतोमुखं नरसिंहं विशनं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विशनं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विशनं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विशनं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विशनं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विशनं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विशनं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विशनं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विशनं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विशनं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विशनं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विशनं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विशनं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विशनं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विशनं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विशनं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विशनं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विशनं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विशनं
विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम्
उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं भीषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं
सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम् उग्रं वीरं महाविष्णुं दिव्यतेजं सर्वतोमुखं नरसिंहं विषणं शन्तं मृत्युनशं नमाम्यहम्